स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रमन्ताय स्वाहा। ओं ऐं ऐं क्रीं मासाद्धरणं सौः सकलाभिं त्रीं गणेश्वरो गणाध्यक्षो गणराजो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाद्धरणं सौः सकलाभिं त्रीं गणमूर्ति गणपति गणनाथ गणजयः गणनाथो गणक्रीडो गणदेवो गणनाथो स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं क्लीं सौः सकलाभिं त्रीं गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणराट् गणाधिराट् गणराट् गणभक्ताङ्गो गणाङ्गो गणदैवतं स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकरणं त्रीं गणवन्द गणसुहृद् गणप्रदः गणप्रियसखः सस्वद्गणः प्रियसुहृदसदः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणप्रियरतो गणप्रीतिवर्तनः गणमण्डलमध्यस्थो गणकेली परायणः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणाग्रणी गणेशानो गणगीतो गणोच्चयः गण्यो गणेदो गणगणसेनो गणो ततः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणभीतिप्रमुद्रो गणभीत्यापारकः गणनाथो गणप्रौढो गणवर्तः गणप्रभुः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणसेनो गणतिरो गणप्राज्ञो गणैकराट् गणाग्रजो गणनामाचा गणपालनतत्परः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणजित् गणगर्भस्थो गणप्रवणवान् सह गणगर्भणिहर्ता गणो गणनमस्कृतः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणाक्षमाङ्घ्रिगुणो गणरक्षणकृतः सदा गणजाता गणगुरुगणप्रणेतः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणागणपरित्रदा गणाधरणोत्तरः गणसेतुगणधुगणकेतुगणाग्रहः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणहेतुगणग्राहे गणानुग्रहकारकः गणागणगुरुगणागणपरप्रदः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणहेतुगणग्राहे गणानुग्रहकारकः गणागणगुरुगणागणपरप्रदः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणसुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभमूर्तिस्य गणभूति गणेशः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणसौख्यप्रदाताय गणदत्तव्रणासनः गणप्रदीतनामाजा गणाभीष्टकरः सदः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणमान्यो गणख्यातो गणविदो गणोत्करः गणपालगणवरगणगौरवदायकः स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं असौं क्रों ये आगच्छ गच्छ पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणगच्छन सन्तुष्टो गणसच्चन्दक सदा गणराजो गणश्रीधो गणाभयङ्करक्षणातु स्वाहा। ओं नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं पंचवक्त्रहनुमन्ताय स्वाहा। ओं ऐं ऐं क्लीं मासाकरणं सौः सकलारिं त्रीं गणमूर्तां शक्तश्च गणसैन्य परस्परः गुणातीतो गुणमयो गुणत्रय विभागकृतो नमो भगवते पंचपदनाय श्रीरामदूताय ओम आं यं क्षरां हुं क्षं। पुत्राय ॐ आं यं चरां जमसों ग्रौं ये आगच्छ पञ्चवक्त्रां स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां जमसों ग्रौं ये आगच्छ पञ्चवक्त्रां स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां जमसों ग्रौं ये आगच्छ पञ्चवक्त्रां स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां जमसों ग्रौं ये आगच्छ पञ्चवक्त्रां स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां जमसों ग्रौं ये आगच्छ पञ्चवक्त्रां स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां जमसों ग्रौं ये आगच्छ पञ्चवक्त्रां स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीगणभूतां शक्तिस्यागणसैन्यपरस्परः गुणातीतो गुणत्रय विभाग कुरुत्व गुणमय गुणमय गुणत्रय विभाग कुरुत्व ॐ ॐ ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणे गुणाकृतिधरगुणशालि गुणप्रिया गुणपूर्णगुणां गुणभो स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं ह्रीं श्रीं गुणागुणवगुणश्रीरगुणपण्डितः गुणश्रेष्ठा गुणेशान गुणेशाधो गुणेश्वरः ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणश्रेष्ठ जगत्सङ्गो गुणसङ्गो गुणैकराट् गुणपृष्ठो गुणभो गुणैकृतिरात्मनः ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणप्रभुसन्तुष्टो गुणैर्वराङ्गः गुणैकपूर्गणश्रेष्ठो गुणज्येष्ठो गुणप्रभु स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुज्जोगुणसम्पूज्योगुणकेन्द्र सदा गुणप्रणयवान् गुणप्रकृते गुणवाजिनमो नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणप्रणतपादाभ्यो गुणोत्सनः गुणवान् गुणसम्पन्नो गुणान् नन्दितमानसः स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणसञ्चार चित्रगुणसञ्चय सुन्दरः गुणघोरो गुणाधारः गुणसंहृतचेतनः ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणात् गुणपूर्णगुणाग्रजगुणपारदृग्गुणप्रचारे गुणयत् गुणागुणवे कुरुत्तो ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं ह्रीं श्रीं गुणागुणगुणगुणः गुणप्रवणवर्तनः गुणघोणचिरो गुणसर्वसंसारज्येष्ठः स्वाहा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं ह्रीं श्रीं गुणदक्षणसमार्धो गुणलक्षणतत्त्ववित्तो गुणहारे गुणकलः गुणसङ्गसकः सदा ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणसंस्कृतं सारगुणतत्त्वेशः गुणकर्मधरो गुणसुकृतगतियो गुणः ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं श्रीं गुणादिशुगुणलिहो गुणवेक्षणलालसा गुणगौरव दाता जागृता गुणप्रदः ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं ह्रीं श्रीं गुणात् गुणसम्बन्धो गुणात् गुणवान्तरं गुणहृद्यो गुणस्थायी गुणदायी गुणोत्कटः ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः सकलं ह्रीं श्रीं गुणचक्रधरो गुणावतारो गुणबान्धवः गुणबन्धु गुणप्राज्ञो गुणप्राज्ञो गुणालयः ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं क्षमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्राणमन्ताय स्वाहा ॐ ऐं ऐं ह्रीं क्लीं सकलं सौः साकालारिं त्रीं गुणदाता गुणप्राणो गुणको भोगुणाश्रियः गुणयाय गुणदाय गुणको गुणपालकः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गुणावृततर गौणो गीर्वाणो गुणगौरवः गुणोत्पूजितबुधो गुणप्रीतिदायकः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गुणवत् दीर्घकीर्तिश्च गुणवत्तरतसौर्धः गुणवत्परतो नित्यं गुणवत्प्रीतिपालकः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गुणवत् गुणसन्तुष्टो गुणवत् रजितस्वः गुणवत् रक्षणवरो गुणवत् प्रणयप्रियः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गुणवत् चक्रसञ्चारो गुणवत् कीर्तिवर्धनः गुणवत् गुणचित्तस्व गुणवत् गुणरक्षकः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गुणवत् पोषणकरो गुणवत् चतुर्सूत्रः गुणवत् सिद्धिदाताय गुणवत् गौरवप्रदः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गुणवत् परमस्वन्तो गुणवत् गुणभूषणः गुणवत् गुणविद्वेषी गुणः सकरणक्षमः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गुणस्तुतो गुणगुज्जप्रलयं गणस्वरः गजो गणपति गजद्विसार्धः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गजाश्वगजगन्नोदो गजराजो गजाननः गजरोद्धरो गजिद्धोद्धरध्वनिः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गजादिशो गजाधारो गजासुरज्योतिरः गजदन्तो गजवरो गजकुम्भो गजध्वनिः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गजमाजो गजमजो गजश्री गजगच्छतः गजामजरोनृत्यं गजपुष्टप्रदायकः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गजोत्पदे गजत्रता गजेर् गजात्वा गजमुख्यो गजकुलप्रवरो गजदैत्यः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गजकेतु गजाध्यक्षो गजसेतो गजाकृते गजमञ्जो गजप्राणो गजसेव्यो गजप्रभो ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गजमुक्तो गजे सानो गजेशो गजमुखः गजदन्तधरो गजानुमद्भो गजवे चमृद्धो ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गजचिन्नो गजाग्रस्तो गजाजय गजाजयः गजराट् गजदुस्तो गज गञ्जकपञ्चकः स्वाहा ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गच्छतोचितदैत्यासुरगच्छत्रादुष्टमः गानाज्ञो गानकुशलो गानदद्वेचकः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गानस्रागी गानरसो गानज्ञानपरायणः गानागमाज्ञो गानाङ्गो गानप्रभुचेतनः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रणमन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मस करणं सौः साकालारिं त्रीं गानगुप्तचित्रो गानविद्याविशारदः गानध्ययो गणव्यो गानध्यानपरायणः ॐ नमो भगवते पञ्चवदनाय श्रीरामदूताय। ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चमग्रहणमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सा करणं सौः सकरणं श्रीं गानभूर्गानसलस्य गानशालिगतश्रमः गानविज्ञानसम्पन्नो गानश्रवणाल साहुनो भुक्तिपञ्चमताय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चमग्रहणमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सा करणं सौः सकलरिं गानयुक्तो गानमया गानप्रणिवान् सदा गानध्याता गानबुद्धे गानोत्सगमनः पुनः स्वाहा नमो भूते पञ्चपुत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चमग्रहणमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सकरणं सौः सकरणं श्रीं गानोत्सुको गानभूमे गानसुको गणोत्सवः गानाङ्गज्ञानमानवान् गानमानवान् गानमेश्वरः नमो भूते पञ्चपुत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चमग्रहणमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सकरणं सौः सकलरिं श्रीं गानभक्त्रणयो गानसमुद्रो गानभूषणः गानसिन्धु गानपुरो गानप्राणो गणाश्रियः नमो भूते पञ्चपुत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चमग्रहणमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सकरणं सौः सकलरिं श्रीं गानैकभूर्गानपुरुषो गानशिक्षो गणैकदृग्गानमत्तो गणरुचि गानवत्प्रियः नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सकरणं सौः सकलरिं श्रीं गानान्तरात्मा गानाढ्यो गानप्रासुरसदा गानमाया गानधरो गानविद्यावसोदकः नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सकरणं सौः सकलरिं श्रीं गानायुतात्मो गानेन्द्रो गानलीनगतिप्रियः गानादिशो गानलयो गानधारोगतिस्त्रः नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सकरणं सौः सकलरिं श्रीं गानहनुमानधो गानभूति गानैकभूत्मान् गानदानदतो गानदानदान विमोहितः नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा ॐ ऐं ऐं ऐलरीं क्लीं सकरणं सौः सकलरिं श्रीं गुरो गुरुधरश्रेणी गुरुदर्पार्पदरत्नः गुरुसदोषगुरुमाय गुरुप्रियः नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा गुरुधरश्रेणी गुरुदर्पार्पदरत्नः गुरुसदो गुरुमाय गुरुप्रियः नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ नमो भूते पञ्चपदनाय श्रीरामदूताय ॐ आं यं चरां पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ नमो भूते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। गुरुधरश्रेणी गुरुतत्त्वार्थदर्शनः गुरुसदो गुरुमाय गुरुप्रियः ॐ नमो भूते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ नमो भूते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। गुरो गुरुकीर्ति गुरुभजो गुरुवट्टा गुरुप्रभो गुरुरक्षणो गुरुद्रोह पराङ्मुखः स्वाहा। ॐ नमो भगवते पञ्चवक्त्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रहनुमन्ताय स्वाहा। ॐ ऐं ऐं ह्रीं ह्रीं असा करणिं सौः सकरणिं श्रीं गुरुविद्या गुरुप्राणो गुरुबाहुरस्यः गुरुदैत्य प्राणहारः गुरुदैत्या पारकः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चमप्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकरणिं श्रीं गुरुगर्भरो गुरुगौरवदाराय गुरुविद्या पारकः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चमप्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गुरुसन्दो गुरुस्कन्दो गुरुजङ्गुरुप्रदः गुरुभावो गुरुगणो गुरुश्री गुरुगणभक्तो ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गुरुरो गुरुपीनां स्वगुरुप्रणीलाल सह गुरुभक्त्यो गुरुकुलस्थायी गुरुकुलसदा ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गुरुसंसेवेत्ताय गुरुमानप्रदायः गुरुधर्मसदारुध्यो गुरुधर्मनिकेतनः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकरणिं श्रीं गुरुते ज्योतिषेत्रो गुरुजिते गुरुधर्माग्रगण्योतो गुरुधर्मधुरन्धरः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकरणिं श्रीं गिरिष्टोग्रसन्तामसुपुनः गुरुपूजितः गुरुधर्माधरो गौरधर्माधारो गदापः स्वाहा ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलाह्रीं श्रीं गुरुशास्त्रविचारणो गुरुशास्त्रकृतोच्चमः गुरुशास्त्रार्थनयो गुरुशास्त्रालय सदा ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलाह्रीं श्रीं गुरुमन्त्रो गुरुश्रेष्ठ गुरुमन्त्रप्रदः गुरुश्री गमनोत्तम प्रायश्चित् निवारकः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकरणिं श्रीं गुरुसंसारसुखदो गुरुसंसारदुःखभक्तो गुरुस्रघा प्रभो गुरुभानो खण्डावतं समर्थो ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकरणिं श्रीं गुरुप्रसन्नमूर्तिश्च गुरुसाविमोचकः गुरुकान्ते गुरुमयो गुरुशासनपालकः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकरणिं श्रीं गुरुतन्त्र गुरुप्राज्ञो गुरुभो गुरुदैवतं गुरुविक्रमसञ्चारो गुरो गुरुविक्रमः स्वाहा ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गुरुक्रमो गुरुप्रेष्ठो गुरुपाखण्डगणकः गुरुगच्छनसम्पन्नो ब्रह्माण्डो गुरुगच्छतः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गुरुपुत्रपणिसखो गुरुपुत्रमयामः गुरुपुत्रपणिनाथः गुरुपुत्रपणप्रदः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 हलो हलो ॐ नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गुरुपुत्रार्थसमो गुरुपुत्रार्थिनः गुरुपुत्रप्राणदाता गुरुभक्तिपरायणः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गुरुविज्ञानभो गुरुवान् वरप्रदः गुरुवान् सुतो गुरुवान् त्रासापारकः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गौरभान् प्रियो गौरभान् गौरवर्तनः गौरभान् भरतरथा गौरभान् सकसदा ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं असा करणिं सौः सकलारिं श्रीं गौरभान् प्रभो गौरभान् पितृप्रणाशनः गौरीति समुत्पन्नः गौरी हृदयनन्दनः ओं नमो भगवते पञ्चमदाय श्रीरामदूताय ॐ आं यं श्रां हुं क्षमस्वं क्रों ये आगच्छ गच्छ पञ्चवक्त्राणवन्ताय स्वाहा ॐ ऐं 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 क्लीं मासा करणं सौः सकरणं श्रीं गौरी स्तनन्दयो गौरी मनोवाञ्छित कुर्दो गौरव गौरगुणः गौरप्रकाशो गौरभैरवः ॐ नमो भूते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गौरी स्तनन्दो गौरी प्रियपुत्रो गदाधरः गौरी वरप्रदो गौरी प्रणयो गौरसच्चमः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गौरी गणेश्वरो गौरी प्रणो गौरवांसः गौरात्मा गौरकीर्तिस्या गौरभावो गरिष्ठदृक्को ॐ नमो भगवते पञ्चपत्राय न श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकलरीं श्रीं गौतमो गौतमीनाथो गौतमी प्राणबलमः गौतमाभिस्मृतो गौतमाभिदायिकः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकलरीं श्रीं गौतम प्रणय प्रभो गौतमा सर्वदुःखः गौतमे तीर्थसञ्चारे गौतमे तीर्थनायकः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गौतमात् पुत्रो गौतमात् गोपदे गोधरो गोपो गोपालप्रीतिरसनः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोपालो गोगणादिशो गोगस्मरणवृतः गोसहस्रो गोपरो गोपगोपीसुकामः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोवर्धनो गोपगोपो गोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचरप्रीतिवर्धे कुरुतो ॐ नमो भगवते पञ्चपत्राय न श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः न सकलरीं श्रीं गोमे गोगश्रोत्रदा गोसन्तापनवर्धनः गोष्ठो गोष्ठाश्रयो गोष्ठपदे गोधनवर्धनः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोष्ठप्रियो गोष्ठमयो गोष्ठाविर्वर्धनः गोलोको गोलगो गोवृत्वर्ता गोसुकापः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोदु गोदु गणप्रेष्ठो गोदग्धागुमयि प्रियः गोत्रं गोत्रपति गोत्रप्रभु गोत्रभयामः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोत्रवृत्तिकरो गोत्रप्रियो गोत्रार्धनासनः गोत्रधारवरो गोत्रप्रभरो गोत्रदेवतं ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः न सकलरीं श्रीं गोत्रविख्यातरमज गोत्री गोत्रपटपालकः गोत्रसेतु गोत्रकेतु गोत्रहेतुगतक्रमस्व ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोत्रत्राणगुरु गोत्रपदे गोत्रे सुपूजितः गोत्रभि गोत्रभिदाता गोत्रभिद्वरदायिकः ॐ नमो भगवते पञ्चपत्राय न श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकलरीं श्रीं गोत्रभे पूजितपदो गोत्रभि शत्रुसूत्रः गोत्रभि विरुद्धार्ध्यं गोत्रभे गोत्रपालकः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोत्रभे तीर्थो गोत्रभित्राजृष्टः गोत्रभे जयदाता जा गोत्रभे प्रणय सदा ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्वाहा ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकलरीं श्रीं गोत्रभे वीरङ्गिता गोत्रभे आनन्ददायकः गोत्रभे गोपनपुरः गोत्रभे सैन्यनायकः ॐ नमो भगवते पञ्चपत्राय श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ पञ्चवक्त्रन्ताय स्व ॐ ऐं ऐ इलरीं क्लीं मासा करणं सौः सकरणं श्रीं गोत्रात् गोप्रियो गोत्रपुत्रे पुत्रो गिरिप्रियः ग्रन्थान्यो ग्रन्थकुरुद्ग्रन्थ ग्रन्थात् ग्रन्थविग्रहः ॐ नमो भगवते पञ्चपत्राय न श्रीरामदूताय ॐ आं यं चरां हुं चमसों क्रों ये आगच्छ गच्छ। पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकालं त्रीं ग्रन्थादि ग्रन्थसञ्चारो ग्रन्थ सर्वलोलभः ग्रन्थादि प्रियो ग्रन्थ प्रियो ग्रन्थार्थतत्त्ववित्तो नमो भूते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थ संसेञ्चरी ग्रन्थवक्ता ग्रहाग्रणे ग्रन्थं गीतगणो ग्रन्थगीतो ग्रन्थादिभूषितः पुनः भुक्ति पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थारम्भस्तुतो ग्रन्थग्राहे ग्रन्थार्थपारधर्को ग्रन्थकृत् ग्रन्थविज्ञानो ग्रन्थसन्दर्भस्वतकः पुनः नमो भूते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थकृत्पूजितमुदो ग्रन्थकरो ग्रन्थपारायणः ग्रन्थपारायणकरो ग्रन्थसन्देपञ्चकः पुनः भूते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थकृत्वरधाता ग्रन्थकृत्वन्तः सदा ग्रन्थानुरक्तो ग्रन्थाङ्गो ग्रन्थानुग्रतायकः पुनः भूते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थान्तरात्मा ग्रन्थार्थपण्डितो ग्रन्थसौहृदः ग्रन्थपारंगमो ग्रन्थगुण ग्रन्थकः स्वाहा ओम नमो भूते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम नमो भूते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थसेतु ग्रन्थहेतु ग्रन्थकेतु ग्रह ग्रह ग्रन्थमुच्यो ग्रन्थकेयो ग्रन्थ ग्रन्थलालसः पुनः भूते श्रीरामदूत यूरोपिति ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थभूमि ग्रहश्रेष्ठो ग्रहकेतु ग्रहाश्रयः ग्रन्थकारो ग्रन्थकारमन्यो ग्रन्थप्रसारकः ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं ग्रन्थश्रमज्ञो ग्रन्थाङ्गो ग्रन्थप्रवणवार्गः ग्रन्थप्रवणसर्वाङ्गो ग्रन्थप्रणेतत्रः ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं इदिगो गीतं गीतगणो गीतकीर्ति गीतविशारदः गीतमत्प्रयासो गीतप्रणयो गीतसंसुरः ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं गीतप्रसन्नो गीतात्मा गीतरलो गीतस्पृहा गीताश्रयो गीतमयो गीततत्त्वार्थकोविदः ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं गीतसंसेहिञ्चेता गीतसङ्गीतशासनः गीतार्थज्ञो गीतातत्त्वं गीतातत्त्वं गीताश्रयः ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं गीतासारगीतवृद्धिगीतविज्ञानासनः गीताशक्तो गीतरिणो गीता विगतसंचरः ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं गीतभूते गीतमृदो गतानसः गीतवाच्यमृदो गीतप्रभो गीततत्त्वार्थवित्तो ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम ऐं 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 क्लीं वत्सा करणं सौः सकरणं त्रीं गीतो गीतवेदज्ञो गीता प्रवणचेतनः गीतवेगतविद्वेषो गीतसंसारमन्त्रः ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों ये आगच्छ गच्छ पंचमग्रहणमन्ताय स्वाहा ओम नमो भगवते पंचमत्राय श्रीरामदूताय ओम आं यं श्रां हुं चमसों क्रों।